श्री गणपत्याधर्वशीर्षाम् ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेशविद्या गणगर्षिः निच्रैगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति
इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्था मनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति यैवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। श्री महागणपति कवचम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्री गुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकां शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वं वासनमवगोचरं रक्तशुक्लप्रभामिश्रमतर्क्यं त्रैपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्यासुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या सुस्तं नमामि गजाननम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्रुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं सुरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्वदया सिन्धु कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभाव पितामह। कवचास्यास्य देवस्य
ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः धर्मार्थ काम मोक्षार्थे विनियोगः प्रकीर्तितः। ओम अस्य श्री महागणपति कवच स्तोत्र महामंत्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपते हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसु बीजाक्षरो मंत्रो वह निजायात्मकस्तथा सर्वांगं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपते चैवा वर वरद वरद सर्वलोकां तथा पातु मूलाधार नियतं मे वसमानाय स्वाहा। षड्विंशत्यक्षरो मंत्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं बम सर्वटङ्कं पातु श्रीमहागणपतये वह निजायात्मको मंत्रो द्वादशाक्षरसंयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हणा। ह्रीं गं श्रीं वसमानय द्वयेन समाद्यतः दशाक्षरो महामंत्रो सर्वकार्येषु रक्षता। गं श्रीप्रप्रसादनाय नमोऽनन्तस्य महामनुः दशाक्षरो मंत्रराजो दश दिक्षु सदावतु। ह्रूं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयो। ओम ग्रां नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वती सुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। यत्कृत्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा च कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवानामाधिपत्यं वै तथा वापमहेश्वरे। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोकं तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगिपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशे पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च
शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत्कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत्कवचमज्ञात्वा यो जपेत् च गणाधिपं दारिद्र्यं परमं लब्ध्वा शोचिरान् मृत्युमवाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेत् नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्री अष्टविनायक स्तोत्रम्। स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः वल्लालस्तु विनायकस्तथमणे चिन्तामणि स्थरे वरे लेड्याद्रौ गिरिजात्मजः सुरवरदो विघ्नेश्वरश्चोझरे ग्रामेराञ्जनसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम्। श्री गणपत्याधर्वशीर्षम्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेशविद्या गणगर्षिः निच्रैगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्था मनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति यैवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्रीमहागणपति कवचम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकां शिवमच्युतां ब्रह्माणां गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वं वासनमवगोचरं रक्तशुक्लप्रभामिश्रमतर्क्यं त्रैपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्यासुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या शुस्तं नमामि गजाननम् अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्रुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये
विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं सुरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्वदया सिन्धु कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभाव पितामह। कवचास्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता। श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपते हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसु बीजाक्षरो मन्त्रो वह निजायात्मकस्तथा सर्वांगं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपते चैवा वर वरद वरद सर्वलोकां तथा पातु मूलाधार नियतं मे वसमानाय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं वं सर्वटङ्कं पातु श्रीमहागणपतये वह निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हण। ह्रीं गं श्रीं वसमानय द्वयेन समाद्यतः। दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षता। गं श्रीप्रप्रसादनाय नमोऽनन्तस्य महामनुः। दशाक्षरो मन्त्रराजो दश दिक्षु सदावतु। ह्रूं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयो। ॐ ग्रां नमः पातु नित्यं वेदवर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। यत्कृत्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा च कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा
पठनात् कवचस्य तु देवानामाधिपत्यं वै तथा वापमहेश्वरे सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोकं तं तं प्राप्नोति सर्वदा गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगिपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशे पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्दत्कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेत् च गणाधिपं दारिद्र्यं परमं लब्ध्वा शोचिरान् मृत्युमवाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन् नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्री अष्टविनायक स्तोत्रम्। स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः वल्लालस्तु विनायकस्तथवणे चिन्तामणि स्थरे वरे लील्याद्रौ गिरिजात्मजः सुरवरदो विघ्नेश्वरश्चोझरे ग्रामेराञ्जनसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम्। श्रीगणपत्याधारवशीर्षाम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं
गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निच्रैगायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्था मनस्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति यैवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री महागणपति कवचम् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकां शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वं वासनमवगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं मह अज्ञानतिमिरान्धस्य
ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या शुस्तं नमामि गजाननम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्रुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं सुरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्वदया सिन्धु कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभाव पितामह। कवचास्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता। श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपते हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसु बीजाक्षरो मंत्रो वह निजायात्मकस्तथा सर्वांगं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपते चैवा वर वरद वरद सर्वलोकां तथा पातु मूलाधार नियतं मे वसमानाय स्वाहा। षड्विंशत्यक्षरो मंत्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं बम सर्वटङ्कं पातु श्रीमहागणपतये। वह निजायात्मको मंत्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हण। ह्रीं गं श्रीं वसमानय द्वयेन समाद्यतः दशाक्षरो महामंत्रो सर्वकार्येषु रक्षता। गं श्री प्रप्रसादनाय नमोऽनन्तस्य महामनुः दशाक्षरो मंत्रराजो
दश दिक्षु सदावतु। ह्रूं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयो। ॐ ग्रां नमः पातु नित्यं वेदवर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं। पठित्वा धारयित्वा च सर्वमासु समालभेत्। यत्कृत्वा यस्तु पठति कवचं देवदुर्लभं। सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती। माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान्। धृत्वा च कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवानामाधिपत्यं वै तथा वापमहेश्वरे। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः। संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं। यं यं चिन्तयते लोकं तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः। कामतुल्योऽपि नारीणां योगी योगिपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च। अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने। भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं। तस्य नश्यन्ति देवेशे पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च। शान्ताय विष्णुभक्ताय शिवपूजापराय च। देव्यर्चनपरायास्मै स्वजनाय महात्मने। ददाति चेद्दत्कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेत् च गणाधिपं। दारिद्र्यं परमं लब्ध्वा शोचिरान् मृत्युमवाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं। जगान्ते कवचं दिव्यं पठेन् नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्री अष्टविनायक स्तोत्रम्। स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः। वल्लालस्तु विनायकस्तथमणे चिन्तामणि स्थरे वरे। लील्याद्रौ गिरिजात्मजः सुरवरदो विघ्नेश्वरश्चोझरे। ग्रामेराञ्जनसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम्। श्रीगणपत्याधारवशीर्षाम्। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वां साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्। औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः
त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेश विद्या गणगर्षिः निचृगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां
प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। सा सर्वविद् भवति, सा सर्वविद् भवति यैवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। श्री महागणपति कवचम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकां शिवमच्युतां ब्रह्माणां गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वं वासनमवगोचरं रक्तशुक्लप्रभामिश्रमतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्या मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या शुस्तं नमामि गजाननम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुर्रुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं सुरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्वदया सिन्धु कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभाव पितामह। कवचास्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता। श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपते हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसु बीजाक्षरो मंत्रो वह निजायात्मकस्तथा
सर्वांगं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपते चैवा वर वरद वरद सर्वलोकां तथा पातु मूलाधारनियतं मे वसमानाय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मम सर्वटङ्कं पातु श्रीमहागणपतये। वह निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके। श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हण। ह्रीं गं श्रीं वसमानय द्वयेन समाद्यतः। दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षत। गं श्रीप्रप्रसादनाय नमोऽनन्तस्य महामनुः। दशाक्षरो मन्त्रराजो दश दिक्षु सदावतु। ह्रूं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयो। ॐ ग्रां नमः पातु नित्यं वेदवर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। यत्कृत्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती। माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान्। धृत्वा च कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवानामाधिपत्यं वै तथा वापमहेश्वरे। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः। संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं। यं यं चिन्तयते लोकं तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः। कामतुल्योऽपि नारीणां योगी योगिपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च। अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशे पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च। शान्ताय विष्णुभक्ताय शिवपूजापराय च। देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्दत्कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेत् च गणाधिपं दारिद्र्यं परमं लब्ध्वा शोचिरान् मृत्युमवाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन् नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्री अष्टविनायक स्तोत्रम्। स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः। वल्लालस्तु विनायकस्तथमणे चिन्तामणि स्थरे वरे। लील्याद्रौ गिरिजात्मजः सुरवरदो विघ्नेश्वरश्चोझरे। ग्रामे राञ्जनसंस्थितो गणपतिः
कुर्यात् सदा मङ्गलम्। श्रीगणपत्याधर्वशीर्षाम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेशविद्या गणगर्षिः निच्रैगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति
इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्था मनस्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति यैवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। श्री महागणपति कवचम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्री गुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकां शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वं वासनमवगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं मह अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। ॐ वागीशाद्यासुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या सुस्तं नमामि गजाननम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्रुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरुवे नमः। गुरुवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं सुरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्वदया सिन्धु कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभाव पितामह। कवचास्यास्य देवस्य
ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः धर्मार्थ काम मोक्षार्थे विनियोगः प्रकीर्तितः। ओम अस्य श्री महागणपति कवच स्तोत्र महामंत्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपते हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसु बीजाक्षरो मंत्रो वह निजायात्मकस्तथा सर्वांगं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपते चैवा वर वरद वरद सर्वलोकां तथा पातु मूलाधार नियतं मे वसमानाय स्वाहा। षड्विंशत्यक्षरो मंत्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं बम सर्वटङ्कं पातु श्रीमहागणपतये वह निजायात्मको मंत्रो द्वादशाक्षरसंयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हणा। ह्रीं गं श्रीं वसमानय द्वयेन समाद्यतः दशाक्षरो महामंत्रो सर्वकार्येषु रक्षता। गं श्री प्रप्रसादनाय नमोऽनन्तस्य महामनुः दशाक्षरो मंत्रराजो दश दिक्षु सदावतु। ह्रूं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयो। ओम ग्रां नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वती सुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। यत्कृत्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा च कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवानामाधिपत्यं वै तथा वापमहेश्वरे। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोकं तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगिपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशे पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय
गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्दत्कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेत् च गणाधिपं दारिद्र्यं परमं लब्ध्वा शोचिरान् मृत्युमवाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेत् नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्री अष्टविनायक स्तोत्रम्। स्वस्ति श्री गणनायको गजमुखो मोरेश्वरः सिद्धिदः वल्लालस्तु विनायकस्तथमणे चिन्तामणि स्थरे वरे लील्याद्रौ गिरिजात्मजः सुरवरदो विघ्नेश्वरश्चोझरे ग्रामेराञ्जनसंस्थितो गणपतिः कुर्यात् सदा मङ्गलम्।